श्रीगणेशाय नमः। ॐ श्रीपरमात्मने नमः। श्रीराधाकृष्णाभ्यां नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणे दशमस्कन्धः पूर्वार्धः अथ प्रथमोऽध्यायः। राजोवाच। कथितो वंशविस्तारो भवता सोमसूर्ययोः राज्ञां चोभयवंश्यानां चरितं परमद्भुतं। यदोश्च धर्मशीलस्य नितरां मुनिसत्तम तत्रांशेनावतीर्णस्य विष्णोर्वीर्याणि शंसनः। अवतीर्य यदोरवंशे भगवान् भूतभावनः कृतवान् यानि विश्वात्मा तानि नो वद विस्तरात्। निवृत्ततर्षैरुपगीयमानात् भवौषधात् श्रोत्रमनोभिरामात् क उत्तमश्लोकगुणानुवादात् पुमान् विरज्येत विना पशुघ्नात्। पितामहा मे समरे मरञ्जयैर्देवव्रताध्यातिरथैस्तिमिङ्गिलैः दुरत्ययं कौरवसैन्यसागरं कृत्वा तरन्वत्सपदं स्म यत्प्लवाः। द्रोण्यस्त्रविप्लुष्टमिदं मदङ्गं सन्तानबीजं कुरु पाण्डवानां। जुगोपकुक्षिं गत आत्तचक्रो मातुश्च मे यः शरणं गतायाः। वीर्याणि तस्याखिलदेहभाजा मन्तर्बहिः पूरुषकालरूपैः प्रयच्छतो मृत्युमुतामृतं च मायामनुष्यस्य वदस्व विद्वन्। रोहिण्यास्तनयः प्रोक्तो रामः सङ्कर्षणस्त्वया देवक्या गर्भसम्बन्धः कुतो देहान्तरं विना। कस्मान्मुकुन्दो भगवान् पितुर्गेहाद्व्रजं गतः क्व वा संज्ञातिभिः सार्धं कृतवान् सात्वतां पतिः। व्रजे वसन् किमकरोन्मधुपुर्यां च केशवः भ्रातरं चावधित्कंसं मातुरद्धा तदर्हणं। देहं मानुषमाश्रित्य कतिवर्षाणि वृष्णिभिः यदुपुर्यां सहावात्सीत् पत्न्यः कत्य भवन् प्रभोः। एतदन्यच्च सर्वं मे मुने कृष्णविचेष्टितं वक्तुमर्हसि सर्वज्ञ श्रद्दधानाय विस्तृतं। नैषातिदुस्सहाक्षुन्मां त्यक्तोदमपि बाधते पिबन्तं त्वन्मुखाम्भोजच्युतं हरिकथामृतम्। सुत उवाच। एवं निशम्य भृगुनन्दन साधुवादं वैयासके स भगवानथ विष्णुरातं। प्रत्यर्च कृष्णचरितं कलिकल्मषघ्नं व्याहर्तुमारभत भागवत प्रधानः। श्रीशुक उवाच। सम्यग् व्यवसिता बुद्धिस्तव राजर्षि सत्तम वासुदेवकथायां ते यज्जाता नैष्ठिकीरतिः। वासुदेवकथा प्रश्नः पुरुषां स्त्रीन् पुनातिः वक्तारं पृच्छकं श्रोतृंस्तत्पादसलिलं यथा भूमिर्द्रप्त नृपव्याज दैत्यानिकशतायुतैः। आक्रान्ता भूरिभारेण ब्रह्माणं शरणं ययौ गौर्भूत्वाश्रुमुखी खिन्ना क्रन्दन्ति करुणं विभोः। उपस्थितान्तिके तस्मै व्यसनं स्वमवोचत ब्रह्मा तदुपधार्याथ सह देवैस्तया सह जगाम सत्रिनयनस्थिरं क्षीरपयोनिधेः। तत्र गत्वा जगन्नाथं देवदेवं वृषाकपिं पुरुषं पुरुषसूक्तेन उपतस्थे समाहितः। गिरं समाधौ गगने समीरितां निशम्य वेदास्त्रिदशानुवाचः। गां पौरुषीं मे शृणुतामराः पुनर्विधीयतामाशु तथैव माचिरम्। पुरैव पुंसावधृतो धराज्वरो
भवद्भिरंशैर्यदुषोपजन्यतां स यावदुर्व्याभरमीश्वरेश्वरः स्वकालशक्त्या क्षपयंश्चरेद्भुवि। वसुदेवगृहे साक्षात् भगवान् पुरुषः परः जनिष्यते तत्प्रियार्थं सम्भवन्तु सुरस्त्रियः। वासुदेवकलानन्तः सहस्रवदनस्वराट् अग्रतो भविता देवो हरेः प्रियचिकीर्षया विष्णोर्माया भगवती यया सम्मोहितं जगत् आदिष्टा प्रभुणांशेन कार्यार्थे सम्भविष्यति। श्रीशुक उवाच इत्यादिश्यामरगणान् प्रजापतिपतिर्विभुः आश्वास्य च महिङ्गीर्भिः स्वधाम परमं ययौ शूरसेनो यदुपतिर्मथुरामावसन्पुरीं माथुरान् शूरसेनांश्च विषयान् बुभुजे पुरा राजधानी ततः सा भूत्सर्वयादवभूभुजां मथुरा भगवान् यत्र नित्यं सन्निहितो हरिः तस्यां तु कर्हिचिच्छौरिर्वसुदेवः कृतोद्वहः देवक्या सूर्यया सार्धं प्रयाणे रथमारुहत् उग्रसेनसुतः कंसः स्वसुः प्रियचिकीर्षया रश्मिन् हयानां जग्राह रौक्मेयी रथशतैर्वृतः चतुश्शतं पारिबर्हं गजानां हेममालिनाम् अश्वानामयुतं सार्धं रथानां च 300 दासीनां सुकुमारीणां द्वेषते समलङ्कृते दुहित्रे देवकः प्रादाद्याने दुहितृवत्सलः शङ्खतुर्यमृदङ्गाश्च नेदुर्दुन्दुभयः समं प्रयाणप्रक्रमे तावद्वरवध्वो सुमङ्गलं पथि प्रग्रहिणं कंसमाभाष्याः शरीरवाक् अस्यास्त्वामष्टमो गर्भो हन्तायां वहसे बुध इत्युक्तः सखलः पापो भोजानां कुलपांसनः भगिनीं हन्तुमारब्धः खड्गपाणि कचे ग्रहीत् तं जुगुप्सितकर्माणं नृशंसं निरपत्रपं वसुदेवो महाभाग उवाच परिसान्त्वयन् वसुदेव उवाच श्लाघनीयगुणशूरैर्भवान् भोजयशस्करः स कथं भगिनीं हन्यात् स्त्रियमुद्वाह पर्वणि मृत्युर्जन्मवतां वीरदेहेन सह जायते अद्य वाब्दशतान्ते वा मृत्युर्वै प्राणिनां ध्रुवः देहे पञ्चत्वमापन्ने देहि कर्मानुगो वशः देहान्तरमनुप्राप्य प्राक्तनं त्यजते वपुः व्रजंस्तिष्ठन् पदैकेन यथैवैकेन गच्छति यथा तृणजलूकैवं देहि कर्मगतिं गतः स्वप्ने यथा पश्यति देहमीदृशं मनोरथेनाभिनिविष्टचेतनः द्रष्टश्रुताभ्यां मनसानुचिन्तयन् प्रपद्यते तत्किमपि ह्यपस्मृतिः यतो यतो धावति दैवचोदितं मनोविकारात्मकमापपञ्चसु गुणेषु मायारचितेषु देह्यसौ प्रपद्यमानः सहतेन जायते ज्योतिर्यथैवोदकपार्थिवेष्वद समीरवेगानुगतं विभाव्यते एवं स्वमायारचितेष्वसौ पुमान् गुणेषु रागानुगतो विमुह्यति तस्मान्न कस्यचिद्रोहमाचरेत् स तथाविदः आत्मनः क्षेममन्विच्छन् दृग्धुर्वै परतो भयम् एषा तवानुजा बाला कृपणा पुत्रिकोपमा हन्तुं नार्हसि कल्याणीमिमां त्वं दिनवत्सलः श्रीशुक उवाच एवं ससामभिर्भेदैर्बोध्यमानोऽपि दारुणः नन्यवर्तत कौरव्यपुरुषादाननुव्रतः निर्बन्धं तस्य तं ज्ञात्वा विचिन्त्यानकदुन्दुभिः प्राप्तं कालं प्रतिव्यूढुमिदं तत्रान्वपद्यत मृत्युर्बुद्धिमतापोह्यो यावद्बुद्धिबलोदयं यद्यसौ न निवर्तेत नापराधोऽस्ति देहिनः प्रदाय मृत्यवे पुत्रान् मोचये कृपणामिमां सुता मे यदि जायेरन्मृत्युर्वा न म्रियेत चेत् विपर्ययो वा किं न स्याद् गतिर्धातुर्दुरत्यया उपस्थितो निवर्तेत निवृतः पुनरापतेत्
अग्नेर्यथा दारुवियोगयोगयोरद्रष्टतोऽन्यन्ननिमित्तमस्ति एवं हि जन्तोरपि दुर्विभाव्यः शरीरसंयोगवियोगहेतुः एवं विमृश्यतं पापं यावदात्मनिदर्शनं पूजयामास वैशौरीर्बहुमानपुरःसरं प्रसन्नवदनाम्भोजो नृशंसं निरपत्रपं मनसा दूयमानेन विहसन्निदमब्रवीत्। वसुदेव उवाच न ह्यस्यास्ते भयं सौम्य यद्वागाः शरीरिणि पुत्रान् समर्पयिष्येस्या यतस्ते भयमुत्थितं। श्रीशुक उवाच स्वसुरवधान्निववृते कंसस्तद्वाक्यसारवेत् वसुदेवोऽपि तं प्रीतः प्रशस्य प्राविशद्गृहम्। अथ काल उपावृत्ते देवकी सर्वदेवता पुत्रान् प्रसूषुवे चाष्टौ कन्यां चैवानुवत्सरं कीर्तिमन्तं प्रथमजं कंसायानकदुन्दुभिः अपर्यामास कृच्छ्रेण सौनृतादतिविह्वलः। किं दुस्सहं नु साधूनां विदुषां किमपेक्षितं किं कार्यं कदर्याणां दुस्त्यजं किं धृतात्मनां दृष्ट्वा समत्वं तच्छौरेः सत्ये चैव व्यवस्थितिं कंसस्तुष्टमना राजन् प्रहसन्निदमब्रवीत् प्रतियातु कुमारोऽयं न ह्यस्मादस्ति मे भयम् अष्टमाद् युवयोर्गर्भान् मृत्युर्मे विहितः किल तथेति सुतमादाय ययावानकदुन्दुभिः नाभ्यनन्दत तद्वाक्यमसतो विजितात्मनः नन्दाध्याये व्रजे गोपायाश्चामीषां च योषितः वृष्णयो वसुदेवाद्या देवक्याद्या यदुस्त्रियः सर्वे वै देवता प्राया उभयोरपि भारत ज्ञातयो बन्धुसुहृदो ये च कंसमनुव्रताः। एतत् कंसाय भगवान् शशंसाभ्येत्य नारदः भूमेर्भारायमाणानां दैत्यानां च वधोद्यमं ऋषेर्विनिर्गमे कंसो यदुन्मत्वासुरानिति देवक्या गर्भसम्भूतं विष्णुं च स्ववधं प्रति देवकीं वसुदेवं च निगृह्य निगडैर्गृहे जातं जातमहन् पुत्रं तयोरजनशङ्कया मातरं पितरं भ्रातॄन् सर्वांश्च सुहृदस्तथा घ्नन्ति ह्यसूत्रुको लुब्धा राजानः प्रायशो भुवि आत्मानमिह सञ्जातं जानन् प्राग्विष्णुना हतं महासुरं कालनेमिं यदुभिः स व्यरुध्यत उग्रसेनं च पितरं यदुभोजान्तकाधिपं स्वयं निगृह्य बुभुजे शूरसेनान् महाबलः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे श्रीकृष्णावतारोपक्रमे प्रथमोऽध्यायः। श्रीराधाकृष्णाभ्यां नमः। ॐ श्रीपरमात्मने नमः। ॐ नमो भगवते वासुदेवाय।